हरि ओम् नमस्कारः मित्राणि। अद्य वयं CPT शिक्षाशास्त्रि BEd प्रवेशिकपरीक्षादृष्ट्या व्याकरणशास्त्रविषये आलोचयामः। अस्माकं विषयः अद्य अस्ति व्याकरणस्य परिचयः, तथैव यावत् सम्भव संज्ञा परिभाषा आगम आदेश सन्धि सुबन्ध तिङन्त कारक प्रत्यय समासविषये आलोचयामः। तर्हि प्रथम अद्य विषयः अस्ति व्याकरणस्य परिचयात्मकानि वस्तुनिष्ठप्रश्नोत्तराणि विषये। तर्हि प्रथमं प्रश्नं पश्यन्तु। अष्टाध्यायी इत्यस्य ग्रन्थस्य रचनाकारः कः? तर्हि पाणिनि अष्टाध्यायी इत्यस्य ग्रन्थस्य रचनाकारः। द्वितीयप्रश्नः पाणिनि प्रणीते शब्दानुशासने। अष्टाध्यायी इत्यस्य ग्रन्थस्य अन्यनाम शब्दानुशासन। तर्हि पाणिनि प्रणीते शब्दानुशासने वा अष्टाध्यायी ग्रन्थे कति अध्यायाः समुपलभ्यन्ते? तर्हि अष्टौ अध्यायाः सन्ति अष्टाध्यायी ग्रन्थे। पाणिनि अष्टाध्याय्याः प्रति अध्यायं कति पादाः सन्ति? पाणिनि अष्टाध्याय्याः प्रति अध्यायं कति पादाः सन्ति? तर्हि प्रति अध्याये 4 पादाः सन्ति। कुल 32 पादाः सन्ति। पश्यन्तु प्रश्न 4। सिद्धान्तकौमुदी इत्यस्य ग्रन्थकारः कः रचनाकारः? सिद्धान्तकौमुदी इत्यस्य ग्रन्थस्य रचनाकारः अस्ति भट्टोजी दीक्षितः। पञ्चमप्रश्नः व्याकरणशिक्षणस्य मुख्यविधिः कः? व्याकरणशिक्षणस्य मुख्यविधिः अस्ति आगमनविधिः। प्रश्न 6। प्रक्रियाकौमुदी इत्यस्य रचनाकारः कः? रामचन्द्रः प्रक्रियाकौमुदी इत्यस्य ग्रन्थस्य रचनाकारः अस्ति। तदेव वेदपुरुषस्य मुखात्मकं वेदाङ्गं किं? तर्हि मुखम् अस्ति व्याकरणं मुखं स्मृतं, मुखं व्याकरणं स्मृतम्। अष्टमप्रश्नः व्याकरणवेदाङ्गस्य कति सम्प्रदायाः सन्ति? 8 सम्प्रदायाः सन्ति एव। नवम प्रश्न सम्प्रति व्याकरण वेदांगस्य प्रतिनिधि ग्रन्थः कः अस्ति? सम्प्रति व्याकरण वेदांगस्य प्रतिनिधि ग्रन्थः अस्ति शब्दानुशासनम्। दशम प्रश्न लिंगानुशासनम् इति ग्रन्थः कः लिखितवान्? लिंगानुशासनम् इति ग्रन्थः ब्याडि महोदयेन लिखितवान्। शब्दानुशासने कस्य उल्लेखः नास्ति? वेदीनिर्माणविधेः उल्लेखः नास्ति एव। 12 प्रश्न वाक्यपदीयं कस्य आचार्यस्य कृतिः अस्ति? भर्तृहरि महोदयस्य वाक्यपदीयम् अस्ति एव। 13 पतञ्जलिप्रणीतः ग्रन्थः कः? तर्हि अष्टाध्यायी उपरि एव महाभाष्यं पतञ्जलिप्रणीतः ग्रन्थः अस्ति महाभाष्यं। 14 प्रश्नः 14 अष्टाध्याय्याः प्रथमसूत्रं किमस्ति? अष्टाध्याय्याः प्रथमसूत्रं किमस्ति? बृधिरादेच् अस्ति। तर्हि भाषाविषये अस्ति वियोगात्मकभाषा हिन्दी। भाषाविनिमयस्य साधनं किमस्ति? विचारः। भाषाणां वर्गीकरणस्य आधारक स्वीकृतः आकृति। भारतीय आर्यभाषासु सर्वप्राचीना भाषा अस्ति वैदिकसंस्कृतभाषा। 19 प्रश्नः पाणिनि महोदयस्य जन्मस्थलं वर्तमानकाले केन नाम्ना प्रसिद्धं? पाणिनि महोदयस्य जन्मस्थलं वर्तमानकाले केन नाम्ना प्रसिद्धं? तर्हि लाहोर नाम्ना प्रसिद्धं। 20 एकः शब्दः सत्यग्जातः सुप्रयुक्तः सर्गे लके च कामधुक् भवति। एकः शब्दः सत्यज्ञातः सुप्रयुक्तः सर्ग लके च कामधुक् भवति। कस्य इदं कथनं? तर्हि महाभाष्यकारस्य पतञ्जलिमहोदयस्य। एकः शब्दः सत्यज्ञातः सुप्रयुक्तः सर्ग लके च कामधुक् भवति। इबडनस्ति पतञ्जलि कस्य अवतारं मन्यते? पतञ्जलि शेषनागस्य अवतार इति मन्यते। 22 व्याकरणस्य व्युत्पत्तिजन्य अर्थः किम् अस्ति? व्याकरणस्य व्युत्पत्तिजन्य अर्थः किम् अस्ति? व्याक्रियन्ते व्युत्पद्यन्ते शब्दाः अनेन इति व्याकरणं। व्याकरणं। 23 प्रश्नः कति व्याकरणानि वेदाङ्गे परिगणितानि सन्ति एव? 9 यथा
ऐन्द्र चांद्र काशकृष्ण कौमार शाकटायन सारस्वतम अपिसड़म साड़कम पाणिनियम। 24 वेदांग रूपेण सर्वाधिक संगृह्य व्याकरणं किमस्ति पाणिनि व्याकरणम्। 25 प्रश्न मुनित्रये केषां समावेशः भवति पाणिनेः कात्यायनस्य पतञ्जलेश्च। कः वार्तिककारः वाक्यकारः कात्यायन। प्रश्न 27 सिद्धान्तकौमुदी इत्यस्य लेखकः कः भट्टोजी दीक्षितः। भट्टोजी दीक्षितकृत प्रौढमनोरमा खण्डनं केन कृतं। टिप्पण्यस्ति प्रौढमनोरमा इत्यस्य खण्डनं पण्डितराजः जगन्नाथेन कृतं। खण्डनं कृतमेव। 29 मनोरमा कुचमर्दनम् इत्यस्य लेखकः कः पण्डितराज जगन्नाथः। 30 वरदराजस्य कानि रचनाकार्याणि सन्ति। वरदराजस्य लघुसिद्धान्तकौमुदी मध्यसिद्धान्तकौमुदी सारसिद्धान्तकौमुदीश्च। वरदराजाचार्यस्य पाणिनि अष्टाध्यायी ग्रंथे कति सूत्राणि सन्ति 3978 सूत्राणि सन्ति। धातवः कतिषु विभक्ताः सन्ति 10 गणेषु विभक्ताः सन्ति। धातुगणानां नामावली का भुआदि अदादि जुहत्यादि दिवादि स्वादि तुदादि रुधादि तनादि क्रयादि चुरादि। 34 शब्देन्दुशेखरः इत्यस्य रचनाकारः कः। शब्देन्दुशेखर इत्यस्य रचनाकार नागेशभट्टः। कस्मिन् गणे अल्पधातवः वर्तन्ते तनादिगणे। तनादिगणे अल्पधातवः सन्ति। कति धातवः 1970। प्रश्न 37 कति माहेश्वराणि सूत्राणि सन्ति 14 माहेश्वरसूत्राणि सन्ति। कानि माहेश्वराणि सूत्राणि नामानि ओइ उन् रुलुक् एउ ऐ ऊ छयवर यमणनं जभै गडदस् जवगडदस् कफ छठ तव कोपै ससर हर्। 39 माहेश्वर सूत्रस्य उत्पत्ति कस्मात् अभूत् शिवस्य डम्बुरुतः 14 माहेश्वरसूत्राणाम् उत्पत्ति अभूत्। प्रश्न 40 माहेश्वर सूत्रे कति मूढस्वरवर्णाः वर्तन्ते तर्हि 5 मूढस्वरवर्णाः वर्तन्ते माहेश्वर सूत्रे अ इ उ ऋ लृ। अ इ उ ऋ लृ 5 मूढस्वराः। 41 भर्तृहरिमहोदयस्य वाक्यपदीये कति काण्डानि सन्ति। भर्तृहरिमहोदयस्य वाक्यपदीये कति काण्डानि सन्ति 3 काण्डानि ब्रह्मकाण्ड वाक्यकाण्ड पदकाण्डश्च। कयोट महाभाष्य उपरि का व्याख्या अस्ति। महाभाष्य उपरि प्रदीप नाम्नी व्याख्या। जयादित्य एवं वामन नामानि व्याकरणाभ्यां सूत्रानुक्रमाभ्याम् अष्टाध्यायी किं वृत्ति ग्रंथम् अलिखितम्। तर्हि काशिका वृत्ति जयादित्य वामन अष्टाध्यायी उपरि। काशिकायाः प्रथम पंचाध्यायान् कः अलिख्यात्। काशिकायाः प्रथम अध्यायतः आरभ्य पंचम अध्यायपर्यन्तं जयादित्याः। अनन्तरं 45 काशिकायाः अन्तस्य अध्यायत्रयस्य लेखकः वामनः अस्ति। तर्हि जयादित्य पंचाध्यायपर्यन्तम् अनन्तरं षष्ठ अध्यायतः अष्टम अध्यायपर्यन्तम् अध्यायत्रयस्य वामनेन लिखितमेव काशिकावृत्ति। 47 न्यासनाम्ना प्रख्यातकाशिकाग्रन्थस्य मूल अभिधानं किम् अस्ति। न्यासनाम्ना प्रख्यातकाशिकाग्रन्थस्य मूल अभिधानमस्ति काशिकाविवरणपञ्जिका। 48 काशिकाविवरणपञ्जिका लेखकः जिनेन्द्रबुद्धि।
49 काशिका उपरि पदमंजरी व्याख्या लेखकः हरदत्तः। 40 क्षम्यतां 50 प्रश्न व्याकरणभूषण सारायुश्च प्रणेता कः अस्ति? कौण्ड्रभट्ट व्याकरणभूषण लिखितवान्, तथैव व्याकरणभूषण सार अपि कौण्ड्रभट्टेन लिखितः। प्रश्न 51 परिभाषा इन्दुशेखरस्य स्रष्टा कः अस्ति? परिभाषा इन्दुशेखरस्य स्रष्टा अस्ति नागेशभट्टः। परिभाषा इन्दुशेखर विषय किमस्ति? पाणिनीयव्याकरणस्य परिभाषायाः विवेचनमस्ति परिभाषा इन्दुशेखरः। 53 नागेशभट्टदीक्षितकृतः प्रौढमनोरमा लिखित व्याख्यानग्रन्थस्य किं नाम अस्ति? नागेशभट्टस्य भट्टदीक्षितकृतः प्रौढमनोरमा उपरि लिखित व्याख्याग्रन्थस्य नाम अस्ति शब्देन्दुशेखरः। शब्देन्दुशेखरः। व्याकरण सिद्धांत मंजूषा लघु सिद्धांत मंजूषा लघु मंजूषा परम लघु मंजूषा रचनाकार। व्याकरण सिद्धांत मंजूषा लघु मंजूषा परम लघु मंजूषा एतेषां ग्रन्थानां रचनाकारः नागेशभट्टः। 56 व्याकरण प्रक्रिया परंपराया पर्यायभूत आचार्यः भट्टदीक्षितसूत्रानुक्रमाणां पाणिनीयव्याकरणस्य व्याख्यानग्रन्थः अस्ति शब्दकौस्तुभः। शब्दकौस्तुभः। व्याकरणस्य प्रक्रियायाः परंपरा पर्यायभूत आचार्य भट्टदीक्षितस्य सूत्रानुक्रमाणां पाणिनीयव्याकरणस्य व्याख्यानग्रन्थः अस्ति शब्दकौस्तुभः। 57 व्याकरणस्य दार्शनिकसन्दर्भ उपरि भट्टदीक्षितस्य विमर्शात्मकग्रन्थः अस्ति व्याकरणमतोन्मञ्जनम्। व्याकरणमतोन्मञ्जनम्। कातन्त्रव्याकरणस्य आचार्यः शिववर्मा। कातन्त्रव्याकरणे कति अध्यायाः कति सूत्राणि च वर्तन्ते? 4 अध्यायाः 1400 सूत्राणिश्च। 60 प्रौढमनोरमा इत्यस्य लेखकः कः? भट्टदीक्षितः। सिद्धान्तकौमुदी उपरि तस्य प्रौढमनोरमा इत्यस्य लेखकः भट्टदीक्षितः। 61 प्रश्न क्षपणकः सिद्धसेनः दिवाकरस्य व्याकरणं किमस्ति? शब्दानुशासनं क्षपणकस्य। जैनेन्द्र व्याकरणस्य आचार्यः देवनन्दी। विश्रांत विद्याधरः व्याकरणस्य प्रवर्तकः कः? वामनः। सरस्वती कंठाभरणं व्याकरणे कति अध्यायाः कति सूत्राणि च सन्ति? 8 अध्यायाः सन्ति सरस्वती कंठाभरणं। 6421 सूत्राणि सन्ति। सरस्वती कंठाभरण इत्यस्य ग्रन्थस्य प्रचोदकः भोजदेवः। जैनशकटायन व्याकरणग्रन्थस्य रचयन पाल्यकीर्ति। पाल्यकीर्ति इत्यस्य अपरनाम शकटायन। पाल्यकीर्ति इत्यस्य अपरनामः अस्ति शकटायन। जैनशकटायने कति अध्यायाः सूत्राणि च सन्ति? 8 अध्यायाः 32 सह 3200 सूत्राणि सन्ति। शिवस्वामी द्वारा प्रवृत्त व्याकरणं किं? शिवशब्दानुशासनम्। सिद्धान्तकौमुदी इत्यस्य तत्त्वबोधिनी व्याख्या लेखकः। एतावत् पर्यन्तं भवतु। अन्यदिने वयं व्याकरणविषये इतोपि ये विषयाः अवशिष्टाः सन्ति तेषां विषये आलोचना कुर्मः। अस्तु।